मङ्गलकवचं रक्ताम्भरो रक्तबपः किरीटी चतुर्भुजो मेषगमो गदावृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद् वरदः प्रशान्तः अङ्गारकः शिरो रक्षेन् मुखं धरणीसुतः श्रवौ रक्ताम्भरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु भराङ्गश्च हृदयं पातु रोहितः कटिं मे गृहे राजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तिप्रियः सदा सर्वाण्यन्यानि च अङ्गानि रक्षेण मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्संशयः इति श्रीमार्कण्डेय पुराणे मङ्गलकवचं रक्ताम्भरो रक्तबपः किरीटी चतुर्भुजो मेषगमो गदावृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद् वरदः प्रशान्तः अङ्गारकः शिरो रक्षेन् मुखं धरणीसुतः श्रवौ रक्ताम्भरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु भराङ्गश्च हृदयं पातु रोहितः कटिं मे गृहे राजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तिप्रियः सदा सर्वाण्यन्यानि च अङ्गानि रक्षेण मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्संशयः इति श्रीमार्कण्डेय पुराणे मङ्गलकवचं रक्ताम्भरो रक्तबपः किरीटी चतुर्भुजो मेषगमो गदावृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद् वरदः प्रशान्तः अङ्गारकः शिरो रक्षेन् मुखं धरणीसुतः श्रवौ रक्ताम्भरः पातु
नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु भराङ्गश्च हृदयं पातु रोहितः कटिं मे गृहे रायश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तिप्रियः सदा सर्वाण्यन्यानि चाङ्गानि रक्षेण मे श्वाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्संशयः इति श्रीमार्कण्डेय पुराणे मङ्गलकवचं रक्ताम्भरो रक्तबपः किरीटी चतुर्भुजो मेषगमो गदावृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अङ्गारकः शिरो रक्षेन्मुखं धरणीसुतः श्रवौ रक्ताम्भरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु भराङ्गश्च हृदयं पातु रोहितः कटिं मे गृहे रायश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तिप्रियः सदा सर्वाण्यन्यानि चाङ्गानि रक्षेण मे श्वाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्संशयः इति श्रीमार्कण्डेय पुराणे मङ्गलकवचं रक्ताम्भरो रक्तबपः किरीटी चतुर्भुजो मेषगमो गदावृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अङ्गारकः शिरो रक्षेन्मुखं धरणीसुतः श्रवौ रक्ताम्भरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु भराङ्गश्च हृदयं पातु रोहितः कटिं मे गृहे रायश्च
मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पाधौ भक्तिप्रियः सदा सर्वाण्यन्यानि च अङ्गानि रक्षेण मे श्वाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्संशयः इति श्रीमार्कण्डेय पुराणे मङ्गलकवचं रक्ताम्भरो रक्तबपहु किरीटी चतुर्भुजो मेषगमो गदावृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अङ्गारकः शिरो रक्षेन् मुखं धरणीसुतः श्रवौ रक्ताम्भरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे गृहे राजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पाधौ भक्तिप्रियः सदा सर्वाण्यन्यानि च अङ्गानि रक्षेण मे श्वाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्संशयः इति श्रीमार्कण्डेय पुराणे मङ्गलकवचं रक्ताम्भरो रक्तबपहु किरीटी चतुर्भुजो मेषगमो गदावृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अङ्गारकः शिरो रक्षेन् मुखं धरणीसुतः श्रवौ रक्ताम्भरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे गृहे राजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पाधौ भक्तिप्रियः सदा सर्वाण्यन्यानि च अङ्गानि रक्षेण मे श्वाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं
सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्संशयः इति श्रीमार्कण्डेय पुराणे मङ्गलकवचम्।